कदाचित् गोपालान् विहितमख संभार विभवान् निरीक्ष्य त्वं शौरे मघवमदमुध्वंसितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छ को वायं जनक भवतामुद्यम इति बभाषे नन्दस्त्वां सुतननु विधेयो मघवतो मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवीं नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीवाहि पशवः इति श्रुत्वा वाचं पितुरयि भवानाह सरसं धिगे तन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिमिन्द्राय ददते इदं तावत् सत्यं यदिह पशवो नकुलधनं तथा जीव्यायासौ बलिरचलभर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टाः ननु धरणि देवाः क्षितितले ततस्तेऽप्याराध्याः इति जगदिथ त्वं निजजनान् भवत्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्चन्तो बलिमददुरुच्चैः क्षितिभृते व्यधुप्रादक्षिण्यं सुभृशमनमन्नादरयुताः त्वमादशैलात्मा बलिमखिलमाभीरपुरतः अवोचश्चैवं तान् किमिह वितथं मे निगदितं गिरीन्द्रोऽनन्वेषः स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलम् समस्तानित्युक्ताः जघृषुरखिला गोकुलजुषः परिप्रीता याताः खलु भवतु पेता व्रजजुषो व्रजं यावत् तावत् निजमखविभङ्गं निशमयन् भवन्तं जानन्नप्यधिकरजसाक्रान्तहृदयो न सेहे देवेन्द्रः त्वतुपरचितात्मोन्नतिरपि मनुष्यत्वं यातो मधुपितपि देवेष्वविनयं विधत्ते चेन्नष्टः त्रिदश सदसां कोऽपि महिमा ततश्च ध्वंसिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं सकिल मघवा दुर्मदनिधिः त्वता वा संहन्तुं प्रलयजलदानम्बरभुवि प्रहिण्वन् विभ्राणः कुलिशमयमभ्रे भगमनः प्रतस्थेऽन्यैरन्तर्दहनमरुताध्यैर्विहसितो भवन्माया नैव त्रिभुवनपते मोहयतिकम् सुरेन्द्रक्रुद्धश्चेत् द्विजकरुणया शैलकृपयापि अनातङ्कोऽस्माकं नियत इति विश्वास्य पशुपान् अहो किन्नायातो गिरिभिदिति सञ्चिन्त्य निवसन् मरुद्गेहाधीश प्रणुदमुरवैरिन्मम गदान् श्रीकृष्णशरणं मम गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।